स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्डाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधमद्वितीयम् प्रातर्नमामि गिरिशं गिरिजार्थदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमौषधमद्वितीयम् प्रातः भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये नुदिनं पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव मनोनिवृत्तिः परमोपशान्तिः सातीधवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येषामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित् सुखैका परमात्मरूप साकासिकाहं निजबोधरूपा कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिव सा काशिकाहं निजबोधरूपा काश्यामि काशी तासी काशी, काशी सर्वप्रकाशिका सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरम् त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला जनमनः साक्षीभूतोन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति इति श्रीशिवप्रातस्मरणपञ्चकस्तोत्रं सम्पूर्णम् प्रातस्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्वाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् तर्नमामि गिरिशं गिरिजार्थदेहम् सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसारोगहरमौषधमद्वितीयम् प्रातन् भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषं महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शं भोः मनोनिवृत्तिः परमोपशान्तिः सातीधवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येषामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूप सा काशिकाह निजबोधरूप कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिव सर्वगतोन्तकर्ता सा काशिकाहं निजबोधरूपा काश्यामि काशी तासी काशी, काशी सर्वप्रकाशिका सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला जनमनः साक्षीभूतोन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थ मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति इति श्रीशिवप्रातस्मरणपञ्चकस्तोत्रं सम्पूर्णम् प्रातः भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहनमम्बिकेशम् खण्डवाङ्गशूलवरदाभयहस्तमीशं संसाररोगहरमौषधमद्वितीयम् तर्नमामि गिरिशं गिरिजार्थदेहम् सर्गस्थितिप्रलयकारणमादिदेवं विश्वेश्वरं विजितविश्वमनोभिरामं संसाररोगहरमौषधमद्वितीयम् प्रातन् भजामि शिवमेकमनं तमाद्यं वेदान्तवेद्यमनघं पुरुषौ महान्तं नामादिवेदरहितं षड्भावशून्यं संसाररोगहरमौषधमद्वितीयम् प्रातः समुद्धाय शिवं विचिन्त्य श्लोकत्रयं ये पठन्ति ते दुःखजातं बहुजन्मसञ्चितं हित्वा पदं यान्ति तदेव शं भोः परमोपशान्तिः सातीधवर्यामणिकर्णिका च ज्ञानप्रवाहविमलादिगङ्गा सा काशिकाहं निजबोधरूपा येषामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूप सा काशिकाह निजबोधरूप कोशेषु पञ्चस्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिव सर्वगतोन्तकर्ता सा काशिकाहं निजबोधरूपा कास्यामि काशी काशी सर्वप्रकाशिका सा काशीविदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरम् त्रिभुवन जननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वे सोऽयं तुरीयसकला तरात्मा साक्षीभूतोन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्ध मन्यत् किमस्ति वसति पुनस्तीर्ध मन्यत् किमस्ति इति श्रीशिवप्रातस्मरणपञ्चकस्तोत्रं सम्पूर्णम्